नारायण सूक्तम्। ओम सहस्रशीर्षं देवं विश्वाक्षं विश्वशंभुवं ईश्वन्नारायणं देवमक्षरं परमं पदम् विश्वतः परमान्नित्वं विश्वन्नारायणगमरिं विश्वमिवेदं पुरुषत्वद्विश्वमुपजीवति पतिं विश्वस्वात्मेश्वरगं शाश्वतगं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणो परो ज्योतिरात्मा नारायणपरः नारायण परं ब्रह्म तत्त्वं नारायणपरः नारायणो परो ध्याता ध्यानं नारायणपरः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगं समुद्रे अन्तं विश्वशम्भुवम् पद्मकोश प्रतीकाशगं हृदय चाप्यदोमुखम् अधो निष्ठाभितस्यान्ते नाभ्यामुपरि तिष्ठति जालमालाकुलं भाति विश्वस्वायतनगमात् सन्ततगं शिलाभिस्तुल्लं वत्याकोशसन्निवम् तस्यान्ते शुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्ने विश्वाचि विश्वतो मुखा शुभ्रभुग्वि भजन्तिष्टन्नाहारमजरकवि तिर्जबुर्दपदशायिरस्मयतस्य सन्तता संतापयति संदेह आपादतलमस्तकः तस्य मध्ये वह्निशिखा अनियोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे बभाश्वरा नीवारशूकवत्वन्नी पीताभाश्वत्वनुपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिशेन्द्र सूक्ष्म परमस्वराज सद्य जातं प्रपद्यामि सद्य जाताय वै नमो नमः भवे भविनाति भवे भवस्व माम् भवत् भवाय नमः ॐ वामदेवाय नमो ज्येष्ठाय नमो षष्ठाय नमो रुद्राय नमो कालाय नमो कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मननमनाय नमः ॐ अघोरेभ्य अथ घोरेभ्य
घोरा घोर करिभ्य सर्वेभ्यः सर्व सर्वेभ्यो नमस्ते अस्तु रुद्र रूपेभ्य ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ओम मृतकं सत्यं परं ब्रह्म पुरुषं कृष्ण पिंगलं उर्धरे तन्विरूपाक्षं विश्वरूपाय वै नमो नमः ओम मृतकं सत्यं परं ब्रह्म पुरुषं कृष्ण पिंगलं उर्धरे तन्विरूपाक्षं विश्वरूपाय वै नमो नमः शांति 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 Srimad Bhagavad Gita, Chapter 12, Vasudeva Sutam Devam Kamsa Chanuramardhanam Devaki Paramo कृष्णं वंदे जगत गुरुं अथ द्वादश अध्यायः भक्ति योग अर्जुन उवाच एवं सततयुक्ताये भक्तास्तं पर्युपाशते ये चाप्यस्करमव्यक्तं तेषां के योगवीत्तमाः श्रीभगवानुवाच मय्यावेशमनो हेमाम् नित्ययोक्ता उपाशते श्रद्धया परयोपेता येताक्षरमनिर्देशम् अव्यक्तं पर्युपाशते सर्वात्र गमचिन्तं च कूटस्थमचलं ध्रुवम् संयमेन्द्रियग्रामं सर्वत्र समबुद्धय ते प्राप्नुवन्ति मामेव सर्वभूतहितेरताः क्लेशोऽधिकतरस्तेषाम् अव्यक्ताशक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्वीरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यास्यमात्पराः अनन्येनैव योगेन मां ध्यायन्त उपाशते
तेषामहं समुद्धता मृत्यु संसार सागरा भवामि न चिरात् पार्थ मय्यावेशित चेतसाम् मयि एव मन आधत्स मयि बुद्धि निवेशय निवासे शशि मयि एव अत ऊर्धम न संशय अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामे चाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदार्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मतयोगमाश्रितः सर्वकर्मफलत्यागं ततः कुरुजतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशेष्यते ध्यानात् कर्मफलत्याग त्यागाच्छन्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रा करुण एव च निर्ममा निरहङ्कार क्षमा दुःखसुखस्कमे सन्तोष्ट सततं योगी यदात्मा दृढनिश्चय मय्यार्पितमनो बुद्धि यो मद्भक्ता शमे प्रियाः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः अनापेक्षा शुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भ परित्यागी यो मत भक्त समेप्य यो नरिष्यति न दृष्टि न शोचोति न कांक्षति शुभाशुभ परित्यागी भक्तिमान् यः समेप्रियः समाशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समासङ्गमिवार्जितः तुल्यान्निन्दास्तुतिर्मौनि सन्तुष्टो येन केनचित् अनीकेता स्थिरमते भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यतोक्तं पर्युपाशते श्रद्धदाना मत्परमा भक्तास्ते दिव मे प्रियाः ॐ तत्सत् इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोग नाम द्वादश अध्यायः वसुदेवसुतां देवं कांसचाणोरमर्दनं देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरु
श्री रामकृष्ण प्रपत्ति आकार शून्यम त्रिगुणैर्विहीनम् ओंकार वेद्यम परमं पवित्रम् आकार शून्यम त्रिगुणैर्विहीनम् ओंकार वेद्यम परमं पवित्रम् प्रपंचकारं परिपूर्णरूपं श्री रामकृष्णं शरणं प्रपद्ये आकार शून्यं त्रिगुणैर्विहीनं ओंकार वेद्यं परमं पवित्रं प्रपंचकारं परिपूर्णरूपं श्री रामकृष्णं शरणं प्रपद्ये येनेषु तैलं दधनीव सर्वे व्याप्तं च विश्वे परमं निदानम् येनेषु तैलं दधनीव सर्वे व्याप्तं च विश्वे परमं निदानम् सर्वाश संस्था हृदय प्रदे श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये धर्माश वृद्ध्यै सुजनाश मुक्त्यै दुष्टा प्रजाया परिवर्तनाय धर्माश वृद्ध्यै सुजनाश मुक्त्यै दुष्टा प्रजाया परिवर्तनाय विश्वे भतीर्णं समतीतमायं विश्वे भतीर्णं समतीतमायं श्री रामकृष्णं शरणं प्रपद्ये रामकृष्णं शरणं प्रपद्ये निप्तानं तं परिपूर्णबोधं सदा समाधौ परिमग्नचित्तं निप्तानं तं परिपूर्णबोधं सदा समाधौ परिमग्नचित्तं कृपा विपूर्णं प्रतितप्तलोकं कृपा विपूर्णं प्रतितप्तलोकं श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये निरामिषवर्णं प्रतिपाद्यलोल्यम् नारीषु मातु समवाप्यवाहम् निदांशु वर्णं प्रतिपाद्यतुल्यं नारीषु मातु समवाप्यवाहम् तद्बोधनं तं च कृतायनेन तद्बोधनं तं च कृतायनेन श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये गङ्गाशुसिक्तं मलिनाम्बुशुद्धं रसोदशक्त अयमेव रुक्मं गङ्गाशुसिक्तं मलिनाम्बुशुद्धं रसेन्द्रशक्ते अयमेव रुक्मं पापेष्टमेवं
विपुनात्यस्तम् पापीष्टमेवम् विपुनात्यस्तम् श्रीरामकृष्णम् शरणं प्रपद्ये श्रीरामकृष्णम् शरणं प्रपद्ये श्रीरामकृष्णम् शरणं प्रपद्ये पाण्डेत्यपूर्णा कठिनैर्वचोभि यद्बोधयन्ते श्रुतिसारभूतम् पाण्डेत्यपूर्णा कठिनैर्वचोभि यद्बोधयन्त श्रुतिसारभूतम् येनैव तत्त्वम् शुभमायितं तम् येनैव तत्त्वम् शुभमायितं तम् श्रीरामकृष्णं शरणं प्रपद्ये रामकृष्णं दुर्गे अरूपं शिशुनाद्विभाति सर्वागमूर्ति सदिशावशास्त्रं दुर्गे अरूपं शिशुमाद्विभाति सर्वाग्यमूर्ति सनदेतशास्त्रा वेदाधिदेव देवाधिदेवोऽपि नरतमाप्तम् देवाधिदेवोऽपि नरतमाप्तम् श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये रामकृष्ण मंगल शासन मंगलम देशिकेन्द्राय यमिनाम चक्रवर्तिने पराशक्ति स्वरूपिण्यै देव्यै मात्रे च मंगलम सत्यासन्दस्य वक्तस्य सुधीरामस्य शूनवे कदाधराय मेरिन्याम् अवतीर्णाय मङ्गलम् कदाधर सुनाम्ने च भक्त्याभिष्टितचेतसे अनादृतानवेद्याय मङ्गलम् ब्रह्मचारिणे सन्निधो दक्षिणेश्वरे अपूर्वकालिका पूजा निरतायस्तु मङ्गलम् मथुरानाथ विश्वासं सेवानिवृतचेतसे तपश्चरणशीलाय योगिशायास्तु मङ्गलम् साधकव्याजसन्दिष्ट सर्वात्माय शुभात्मने सर्वतन्त्रस्वतन्त्राय नित्यसिद्ध्याय मङ्गलम् तपसि ब्रह्मचर्ये च ध्याजस्वस्वहदर्विणे कस्यासि शारदारभ्य वर्ते भवतु मङ्गलम् तोतापुरि यति प्राप्त चरमाश्रमहेतुके समाधो निर्विकल्पाक्ये सुदीर्घस्ताय मङ्गलम् स्थिताय मातुरादेशात् जगत् उद्धार कारणात् पूर्णाहन्ता स्थितो भाव मुखे भवतु मङ्गलम् पश्यते मातरं स्त्रीषु मृत्पिण्डं कञ्चनं तथा सर्वभूतेषु चो ब्रह्म मायातीताय मङ्गलम् सदारपि विरक्तानां यतिनां पुरतास्तुया सदाशिवस्वरूपाय तस्मै भवतु मङ्गलम् ब्रह्मानन्दानिदर्शिष्य गणकोचपदायते तेषु दीप्तात्मबोधाय परमहंसाय मङ्गलम् गच्छ वेदान्तसिंहेन विवेकानन्दरूपिणा
अपास्तनिद्राभुर्येन कारितस्मै च मंगलम् संसार सागरोत्तार चेतुभूतांत्रणेन वे गुरवे सर्वलोकानं रामकृष्णाय मंगलम् ओम स्थापकाय च धर्मस्य सर्वा धर्मस्वरूपिणे अवतार वरिष्ठाय रामकृष्णाय मंगलम् मंगलम् गुरुदेवाय देव्यै मात्रे च मंगलम् मंगलम् भक्तवृन्देभ्य सर्वलोकाय मंगलम् मंगलम् भक्तवृन्देभ्य सर्वलोकाय मंगलम् मंगलम् भक्तवृन्देभ्य सर्वलोकाय मंगलम् धर्मस्य सर्वधर्मस्वरूपिणे अवतार वरिष्ठाय रामकृष्णाय ते नमः जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोषित्वा प्रणमामि मुहुर्मुहुः नमः श्रीयतिराजाय विवेकानन्दशूरये सच्चेत सुकाश्वरूपाय स्वामिने तापहारि ओम शांति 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 हरिः ओम तत्सत् श्री रामकृष्णार्पणमस्तु जय श्री गुरु महाराज जी की जय जय महामाय की जय जय स्वामी जी महाराज जी की जय जय गंगा माई की जय। आजकेर मतो प्रभाती एखाने शेष हलो सबाइके आंतरिक शुभेच्छा सकलेर मंगल प्रार्थना करे आजकेर मतो प्रभाती थेके बिदाय निच्छी।